प्रभातम सर्वेशम। आदौ प्रार्थनां कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुनैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। सर्वेषां हार्दं स्वागतम्। अद्य वयं यावन्तः श्लोकाः सन्ति तेषां सर्वेषां पुनरावर्तनं पुनः पूर्वं पठनकौशलविभागस्य अभ्यासान् कुर्वन्तु इति मया उक्तमासीत्, तस्य च अभ्यासं कुर्मः। आदौ अमरपङ्क्तीनां पुनरावर्तनं कुर्मः। तत्र सर्वेषाम् अमरपङ्क्तीनां सर्वासाम् अमरपङ्क्तीनाम् एकवारमेव प्रदर्शयतु इति उक्तमासीत्, अतः तेषाम् अभ्यासं कुर्मः। अत्र प्रत्येकं पाठे याः अमरपङ्क्तयः सन्ति ताः सर्वाः अपि अत्र योजिताः, एकैकशः अवकाशं ददामि। पूर्वं पठितम् इति कारणतः केवलं वाचयितुं न पाठयामि पुनः, यदि पाठनम् अपेक्षते तर्हि वदन्तु। आदौ रजनी भगिनी। नमस्ते भगिनी। नमस्ते। You read, I'll start. भवती पठितुं शक्नोति चेत् पठतु, अन्यथा अहं पाठ। अच्छा अच्छा। रात्रिः निशा निशातिनी, रात्रि स्त्रियामा षडदा शपा पदच्छेदा। निशा निशीथिनी, रात्रिः स्त्रियायामा त्रियामा षडदा शपा। आकाशः नभो अन्तरिक्षम् गगनम् अनन्तम् सुरवर्तमखम् पदच्छेदः। नभ अन्तरिक्षम् गगनम् अनन्तम् सुरवर्तमखम्। धन्यवादः भगिनी। धन्यवादः। एकवारं केवलम् अमरपङ्क्तिम् अहं पठामि। रात्रिः निशा निशीथिनी, रात्रिः त्रिया मा क्षणदाक्षपा। अत्र रात्रिः इत्यत्र पदच्छेदः मया कृतः, यदि मेलयित्वा वदन्ति तर्हि निशा निशीथिनी, रात्रिस्त्रिया मा क्षणदाक्षपा। एवम् आकाशः इत्यस्य नभोऽन्तरिक्षं गगनम् अनन्तं सुरवर्त्मखम्। सुरवर्त्म इति एकमेव पदं, तथैव उच्चारयामः। अग्रे प्रकाश मोहिनी भगिनी। राम राम भगिनी। राम राम राम। ज्योत्सना चंद्रिका कौमुदी, ज्योत्सना पदछेदा चंद्रिका कौमुदी ज्योत्सना। इंदु हिमांशु चंद्रमा, चंद्रः इंदु कुमुद बांधवा। विधु सुदांशु शुभ्रांशु रोषधीशो निशापति। पदछेदा हिमांशु चंद्रमा, चंद्रः इंदुः कुमुद बांधवः। विधु सुधांशु शुभ्रांशु ओषधीशा निशापतिः। धन्यवादः भगिनी। धन्यवादः। अहम् एकवारं पठामि। ज्योत्स्ना चंद्रिका कौमुदी ज्योत्स्ना।
अत्र कौमुदी कौ इति औकारः एव श्रूयेत, न तु ओकारः। इन्दुः हिमांशुश्चन्द्रमाश्चन्द्रः इन्दुः कुमुदबान्धवः विधुःसुधांशुशुभ्रांशुरोषधीशो निशापतिः। अत्र द्वितीयपङ्क्तौ पदच्छेदम् इच्छन्ति चेत् विधुःसुधांशुशुभ्रांशुः ओषधीशो निशापतिः इति एवं पठनीयम्। अग्रे अत्र बहु विवरणं न करोमि, यतोहि पूर्वम् अस्माभिः पठितमस्ति। केवलं के सन्ति इति तावदेव अत्र मया आहत्य सङ्ग्रहणं कृतमस्ति। श्रीनिवासन् महोदय। राम राम भगिनी। राम राम राम। अमरः आदर्शपुरुषः श्रीरामः कविप्लवग शाखा मृग वलीमुखाः मर्कटो वानर कीशो वरोकाः कपिः प्लवङ्गः प्लवगः शाखामृगः वलीमुखः मर्कटः वानरः कीशः वनौकाः। सम्यक् महोदय, धन्यवादः। धन्यवादः। अहम् एकवारं पठामि। वानरः कपिप्लवङ्गप्लवगशाखामृगवलीमुखाः मर्कटो वानरः कीशो वनौकाः। अत्रापि पदच्छेदादिकं भवन्तः जानन्ति। अत्र उपरि मया अमरपङ्क्ति अमरः पुनः कस्मिन् पाठे एतदुक्तम् इति निर्दिष्टम्। अग्रे पश्यामः। प्रायः सूर्यस्य नामानि बहुधा बहूनि दत्तानि अत्र, तेषामपि अभ्यासं कुर्मः। नटराज महोदय। राम राम भगिनी। राम राम राम। सूर्य सुरसूर्यार्यमादित्य द्वादशात्मादिवाकराः भास्कराहस्कर भग्न प्रभाकर विभाकराः। अदच्छेद सूरः सूर्यः अर्यम आदित्यः द्वादशात्मा दिवाकरः भास्करः भास्करः अहस्करः ब्रह्मः प्रभाकरः विभाकरः। धन्यवादः महोदय। धन्यवादः। सूर्यः सूरसूर्यार्यमादित्यद्वादशात्मदिवाकराः भास्कराहस्करब्रह्मप्रभाकरविभाकराः। एवं पदच्छेदं ज्ञातवन्तः। पुनः अग्रे सूर्यस्य नामानि बहूनि दत्तानि इति कारणतः प्रश्नः प्रायः अधिकं पर्यायपदेव अयं प्रश्नः भवितुम् अर्हति, अतः तस्य अभ्यासः करणीयः। जयश्री भगिनी। नमस्ते। अमरः आदर्शपुरुषः श्रीरामः सूर्य भास्वान विवास्वन सप्ताश्च हरिदश्व उष्णरश्मिः विकर्तन अर्कः मार्तण्डः वीरः अरुणः पूर्ण वरुणः पूषः भास्वान विवस्वान सप्ताश्च हरिदश्वः उष्णरश्मिः विकर्तनः अर्कः मार्तण्डः वीरः अरुणः पूषः। भगिनी अहम् एकवारं पाठयामि, अनुवदतु।
भास्वद्विवत्स्वत् भास्वदिवस्व विवस्वत् भास्वदिवस्वत् सप्ताश्व सप्ताश्व हरिदश्वोष्णरश्मयः हरिदश्वोष्ण रश्मयः हरिदश्वोष्ण हरिदश्वोष्ण रश्मयः रश्मयः हरिदश्वोष्ण रश्मयः हरिदश्वोष्ण रश्मयः विकर्तनार्कमार्तण्ड विकर्तनार्कमार्तण्ड मिहिरारुण मिहिरारुण पूषणः पूषणः धन्यवादः भगिनी सूर्यः भास्वद्विवत्स्वत् सप्ताश्व हरिदश्वोष्णरश्मयः विकर्तनार्कमार्तण्ड मिहिरारुणपूषणः प्रायः अत्र एकविंशति नामानि दत्तानि इति चिन्तयामि अग्रे सीतारामन् महोदय राम राम महोदय राम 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 चिमानिस्तर निर्मित्रा मित्रा चित्र भानुर निरोचनका विरोचनका विभाव विभाव सु ग्रहपति पिशाम पदिरहर पति ही भानुर हमस सहस्राम सुस्तपन सवितार विहि पदच्छेद का चुमणि ही तरणी मित्र चित्रभानु विरोचन विभावसु ग्रहपति तुषापति अहर्पति भानु हंस सहस्रांशु तपन सबिता रवि धन्यवाद महोदय धन्यवाद अत्र मित्र इति सूर्यस्य पर्यायपदम् मित्रमिति यत् फ्रेंड इति यद् वदामः तत्र मित्रम् इति नपुंसकलिङ्गः पठामि एकवारं सूर्यः द्युमणिस्तर निर्मित्रश्चित्र भानुर्विरोचनः विभावसुर्ग्रहपति स्विषां पतिरहर्पतिः भानुर्हंसः सहस्रांशुस्तपनः सविता रविः यदि पद अत्र पादे छेदं विभागम् इच्छन्ति चेत् द्युमणिस्तर निर्मित्रः चित्रभानुर्विरोचनः विभावसुर्ग्रहपतिः द्विषां पतिरह रहर्पतिः भानुर्हंसः सहस्रांशुः तपनः सवितारविः एवं विभागः करणीयः यदि छेदम् इच्छन्ति चेत् अग्रे हरिन् मेहता महोदय राम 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 महोदय राम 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 पिता तातस्तु जनकः पिता पदच्छेदः तातः तु जनकः पिता मंत्री मंत्री दिसचिवो मात्यः पदच्छेदः मंत्री दिसचिवः अमात्यः राजा राजा राट्पार्थिव क्ष्माभृन्नुपभूप महीक्षितः राजा राट्पार्थिवः क्ष्माभृत् नृपः भूपः महीक्षितः धन्यवादः महोदय धन्यवादः गुरोः उपदेशः इति पाठात् पङ्क्तयः अत्र निर्दिष्टाः पिता तातस्तु जनकः पिता मन्त्री मन्त्रीधी सचिवो मात्यः राजा राजा
राजा राट पार्थि वक्ष्मा भन्रप भूप महीक्षितः। यदि अत्र पदच्छेदम् इच्छन्ति क्ष्माभृत् इति करणीयम्। राजा राट पार्थि वक्ष्माभृत् नृप भूप महीक्षितः इति एवं पदच्छेदः। अग्रे वृंदा भगिनी। राम राम महोदय। राम राम राम। अमरः बालको ध्रुवः वनम् अटव्यरण्यं विपिनं गहनं काननं वनं। पदच्छेदः अटवी अरण्यं विपिनं गहनं काननं वनम्। समयः कालो दिष्टोऽप्यनुहापि समयः कालो दिष्टोऽप्यनेहापि समयः। पदच्छेदः कालः दिष्टः दिष्टः अपि अनेहा अपि समयः। धन्यवादः भगिनी। तत्र जानन्ति एव यत्र रक्तवर्णः अस्ति तत् किं पादपूरणार्थम् उपयुक्तं, परन्तु पर्यायपदं तन्न भवति। वनम् अटव्यरण्यं विपिनं गहनं काननं वनम्। समयः कालो दिष्टोऽप्यनेहापि समयः इति एवम्। वस्तुतः अत्र प्रश्नं पृष्टवान् महोदयः, कण्ठपाठः अमरपङ्क्तीनां कण्ठपाठः करणीयः वा इति। कुर्वन्ति चेत् बहु उत्तमम्। यदि केवलं पर्यायपदानि पदच्छेदसहितम् एवं स्मरन्ति चेत् सम्यक्। तत्र वस्तुतः कण्ठपाठार्थं नास्ति, परन्तु भवतां पर्यायपदानां ज्ञानं भवतु इति कारणतः पङ्क्तयः दत्ताः। अतः शान्ता भगिनी। हरि ओम् भगिनि। हरि ओम्। पत्नी पत्नी पाणि गृहीति च द्वितीया सहधर्मिणी भार्या जायात पुंभूमिः दाराः स्यात्तु कुटुम्बिनी। पदच्छेदः पत्नी पाणिगृहीति च द्वितीया सहधर्मिणी भार्या जाया अथ पुंभूम्नि दाराः स्यात् तु कुटुम्बिनी। धन्यवादः भगिनि। धन्यवादः। पत्नी पत्नी पाणिगृहीति च द्वितीया सहधर्मिणी भार्या जायाथ पुंभूम्नि दारा स्यात् कुटुम्बिनी। अत्र स्यात् तु इति अस्ति, अतः स्यात्तु तत्र आग्रहः दातव्यः उच्चारणसन्दर्भे। अग्रे पद्मा नारायण भगिनी। राम राम राम। राम राम। पंडितः विद्वान् विपश्चित् दोषज्ञः संख्यावान् पंडितः कविः। विद्वान् पदच्छेदः विद्वान् विपश्चित् दोषज्ञः संख्यावान् पंडितः कविः। सम्यक् भगिनी, धन्यवादः। धन्यवादः। पण्डितः विद्वान् विपश्चित् दोषज्ञः संख्यावान् पण्डितः कविः। कस्यचित् प्रश्नः अस्ति
किमर्थं रक्तवर्णेन सूचितं तानि पर्यायपदानि न अतः रक्तवर्णेन सूचितानि संध्या भगिनी संध्या भगिनी संध्या भगिनी श्रूयते अस्तु अनन्तरम् अवकाशं ददामि गोपाल कृष्णन् महोदय राम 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 भगिनी राम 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 धनम् द्रव्यं वित्तं स्वापतेयं रिक्तं रिक्तं धनं वसु हिरण्यं द्रविणं जिम् जिम्नम् जिम्नम् विभवा अपि हिरण्यं द्रविणं जिम्नम् अर्थरे रै विभवा अपि पदच्छेदः द्रव्यं वित्तं स्वापतेयं रिक्तं रिक्तं धनं वसु हिरण्यं द्रविणं जिम्नम् अर्थः राह विभवः अपि धन्यवादः महोदय धन्यवादः धनम् द्रव्यं वित्तं स्वापतेयं रिक्तं रिक्तं धनं वसु हिरण्यं द्रविणं द्युम्नमर्थरै विभवा अपि अत्र पदच्छेदमिच्छन्ति चेत् हिरण्यं द्रविणं द्युम्नम् अर्थरै विभवा अपि इत्यपि शक्यते दाराः इति नित्यबहुवचनान्तशब्दः कस्यचित् प्रश्नः अस्ति एकवारं पूर्वं स्लैड् प्रदर्शयामि दाराः इति नित्यं बहुवचनान्तशब्दः तत्र एकवचनं नास्ति एव बहुवचनमेव अपि इति भार्या इत्यस्य नास्ति पर्यायपदं तत्र रक्तवर्णेन सूचितं मया यत्र यत्र रक्तवर्णेन सूचितं तत्सर्वं पर्यायपदं न इत्येव तात्पर्यम् गायत्री भगिनी भूर्भूमि रचलनात् नान्ता रसा सॉरि अमरः उद्योगात् लभते धनं भूमिः भूर्भूमि रचलनान्ता भूर्भूमि रचलनान्ता रसा विश्वांबरा स्थिरा धरा धारित्री धरणी धरणी क्षोणी जया काश्यपी क्षीति क्षोणिज्या काश्यपी क्षिति पदच्छेदः भूः भूमिः अचला अनन्ता रस विश्वंभरा तिरा धरा धरित्री धरणी क्षोणी ज्या
काश्यपि क्षिति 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 धन्यवादः भगिनी भूमिः भूर्भूमिरचलानन्ता रसा विश्वंभरा स्थिरा धरा धरित्री धरणिः क्षोणी ज्याकाश्यपि क्षितिः अत्र यदा स्तोत्रं वा श्लोकं वा उच्चारणं कुर्मः विसर्गात् अनन्तरं क्ष इति अस्ति चेत् तत्र विसर्गः पूर्णः उच्चारणीयः धरणिः क्षोणि इति एवं करणीयं यदि ककारः अस्ति चेत् धरणि क्षोणि धरणि ककारस्य ककारः अस्ति चेत् यथा उपध्मानीयम् उच्चारयामः उदाहरणार्थं प्रभवो विभवः शुक्लः प्रमोदूतः प्रजापतिः दूतः प्रजापतिः इत्यत्र उपध्मानीयम् उच्चारयामः परन्तु अत्र षकारः यत्र भवति तत्र सः नियमः न अन्वेति अग्रे संध्या भगिनी अस्ति वा भगिनी हरि ओम हरि ओम नमस्ते भगिनी नमस्ते नवरात्रि महोत्सव पूजा नमस्यापचिति पूजा नमस्यापचिति पचिति सपर्या चर्हणा समाह पूजा सपर्या अपचितिः सपर्यः अर्चः अर्चा अर्हणा माता जननी जनयित्री प्रसूर माता जननी जनयित्री प्रसूः माता जननी अस्तु धन्यवादः भगिनि दोषमासीत् वा न न न पूजा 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 नमस्यापचितिः सपर्या चार्हणा समाः माता जनयित्री प्रसूर्माता जननी अग्रे वेङ्कटमहोदय राम राम भगिनी अमरः नवरात्र महोत्सवः सिंहो मृगेन्द्र पश्यास्य हर्यक्ष केसरी हरिः पदच्छेदः सिंहः मृगेन्द्रः पञ्चास्य पञ्चास्य हर्यक्षः केसरी हरिः एकवारं पुनः वदामि सिंहः सिंहो मृगेन्द्र पश्यास्य हर्यक्ष केसरी हरिः उत्सवः क्षण उद्दोर्षो मह उद्धवः उत्सवः क्षणः उद्दर्षः महः उद्धवः उत्सवः धन्यवादः महोदय पञ्चास्य सिंहः सिंहो मृगेन्द्रः पञ्चास्यः हर्यक्षः केसरी हरिः उत्सवः क्षण उद्धर्षो मह उद्धव उत्सवः अग्रे